नमस्ते। समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। यदि मिलित्वा वर्तिष्यते तर्हि उभयोरपि राष्ट्रयोः 80,200,000,000 गुणाः भवेयुः इति चीना राष्ट्रसन्दर्शने श्री नरेन्द्रमोदी महोदयः प्रास्थौत्। भीकरवादं विरोद्धुं चैना राष्ट्रं भारतराष्ट्राय साहाय्यम् आचरेत् इति चैना राष्ट्र अध्यक्षः शी जिनपिंग अपि प्रस्तौति स्म। आगोलवित्तव्यवस्थां सुस्थिरतां कर्तुं द्वे अपि राष्ट्रे सहवर्तित्वेन वर्तितुं भारत-चीना सीमासम्बन्धि तर्कविषयान् चर्चायाः परिहर्तुं च शक्यते। सीमाप्रदेशेषु परिहारस्य आवश्यकता उभयनेतारौ सम्भाषणे स्पष्टीकुरुताम्। अस्मिन् विषये शाश्वतपरिहारार्थं यत्नं करिष्यतीति च तौ प्रास्थौताम्। केरल बैंक इति नाम्नः केरलसर्वकारवित्तालये अभिलेखक मुद्रास्वामी तस्तिकासु PSC संघः अपेक्षां स्वीकरोति। सामान्यविभागे 7,200, सहकारी संघे 2,200 कर्मकरेभ्यः अपि अवसराः लभन्ते। केरलवित्तालयस्य चरित्रे इदं प्रथमतया PSC संघः नियमनं करोति। 1929 वर्षे प्राबल्ये आगतस्य केरलवित्तालयस्य 5,000 परं कर्मकराः सन्ति। 50,000 कोटि रूप्यकाणां ऋणवितरणं कृत्वा राज्यस्य प्रथमः वित्तालयः इति ख्यातिं च केरल सर्वकारवित्तालयः अवाप। सहकारिमेखलायाम् एष्या राष्ट्रेषु प्रथमस्थानम्, आगोलतले 8मं स्थानं च अलङ्करोति केरल सर्वकारवित्तालयः। धन्यवादः।